सौन्दर्यलहरी। शिवशक्त्या युक्तो यदि भवति सक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। अतस्त्वाम् आराध्यां हरिहरविरिञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यः प्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवम् विरिञ्चिः सञ्चिन्वन् विरचयति लोकानविकलम्। वहत्येनं सौरि कदमपि सहस्रेण शिरसाम् हरः संसुग्धैनं भजति बसितो धूलनविधिम्। अविद्यानाम् अन्तस्थिमिरमिहिरद्वीपनगरी जडानाम् चैतन्यस्थबकमकरन्दश्रुतिझरी दरिद्राणाम् चिन्तामणिगुणनिका जन्मजलधौ निमग्नानाम् दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभित्यभिनया। भयात्रातुम् दातुम् फलमपि च वाञ्छासमधिकम्। शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननी पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुः पौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः। तथापेकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गात्ते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणः काञ्चीदाम करिकलभकुम्भस्तननता परिक्षीणा मध्ये परिणत शरश्चन्द्रवदना। धनुर्बाणान् पाशं श्रेणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमदितुः आहो पुरुषिका। सुधा सिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपोप वनवति चिन्तामणिगृहे। शिवाकारे मञ्चे परमशिव पर्यङ्कनिलयाम् भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरी।